शुभ मध्यान। अधुना किम शब्दस्य का के काः स्त्रीलिंग रूप पश्यामः। का के काः एकवचनम् द्विवचनम् बहुवचनम्। एषा का, एषा बालिका। सा दूरे अस्ति, सा बालिका। एते के, एते बालिके। दूरे अस्ति चेत् ते बालिके। एताः काः समीपे, एताः काः, एताः बालिकाः, ताः बालिकाः। अधुना उदाहरणं पश्यामः। छुरिका आनय, छुरिका। हा, एषा का, एषा छुरिका। उत्तमम्। अधुना समीपे अस्ति छुरिका, मम समीपे छुरिका अस्ति, एषा छुरिका। तत्र गच्छ। हा, मम समीपे नास्ति, क्वचित् दूरे अस्ति। सा छुरिका एका अस्ति, एका, एका छुरिका। सा छुरिका अस्ति। गच्छ। उत्तमम्। अधुना स्थालिका, स्थालिका आनय, स्थालिका। हा, आनय। एषा का, एषा का, एषा का, सर्वेश, एषा स्थालिका। वद, स्थालिका। एका स्थालिका, एषा एका स्थालिका। समीपे अस्ति, दूरे। हा, सा स्थालिका। एते के, द्वे थालिके अस्ति चेत् वद, द्वे थालिके स्तः। आनय, द्वे स्थालिके। तत्र गच्छ। द्वे स्थालिके, द्वे स्थालिके। एताः स्थालिकाः, एते स्थालिके, एताः स्थालिकाः। अधुना अनेकम् उदाहरणं पश्यामः। मार्जनी, मार्जनी। ब्रूम् आनय, ब्रूम्। हा, उत्तमम्। आनय, अत्र आगच्छ। एषा मार्जनी, एषा का मार्जनी, मार्जनी। तत्र गच्छ। सा का, सा मार्जनी। हा, गच्छ। मार्जनी, मार्जन्यौ, मार्जन्यः। एषा मार्जनी, एते मार्जन्यौ, एताः मार्जन्याः, मार्जन्यः। कर्तरी आनय, कर्तरी। हा, आगच्छ। हा, कर्तरी दर्शय, कर्तरी। हा, एषा का कर्तरी। हा, तत्र गच्छ। सा का, सा का, दर्शय। सा का, सा, सा कर्तरी। हा, एते के, गच्छ। द्वे अस्ति चेत् एते के, एते कर्तर्यौ। बहु अस्ति चेत् एताः काः, एताः कर्तर्यः। अधुना वयं चालनी पश्यामः। हा, चालनी आनय। एषा का, एषा चालनी, एषा चालनी। हा, तत्र गच्छ। हा, सा का, सा चालनी। मम अहम् उत्तरं वदामि, सा चालनी। परन्तु समीपे अस्ति, भवतः समीपे अस्ति, एषा चालनी। मम समीपे नास्ति, सा चालनी। गच्छतु। चालनी, चालन्यौ, चालन्यः। अधुना अङ्कणी, अङ्कण्यौ, अङ्कण्यः पश्यामः। अङ्कणी पेन्सिल् आगच्छति। अङ्कणी, अङ्कणी। एषा का, एषा का, एषा अङ्कणी, एषा का अङ्कणी। हा, तत्र गच्छ। हा, अहं प्रश्नं पृच्छामि भवतां कृते। सा का, सा अङ्कणी। हा, अङ्कणी, एका अङ्कणी। द्वे अस्ति चेत् अङ्कण्यौ, बहु अस्ति चेत् अङ्कण्यः। लेखनी आनय, लेखनी। हा, उत्तमम्।
लेखनी दर्शय। हाँ का लेखनी एशा लेखनी। हाँ द्वय अस्ति चेत् लेखन्यौ, बहु अस्ति चेत् लेखन्यः। हाँ सा का? हाँ सा का? सा लेखनी। उत्तमम्। गच्छतु अधुना का के का पाठः समाप्तः।